पश्यन्तु मित्राणि, एते के? एरा कारा? एते वानराः सन्ति। एरा बानर। वानराः किं कुर्वन्ति? बानरेरा की करछे? वानराः सुखेन उपविशन्ति। बानरेरा आरामे बसे आछे। वानराः कुत्र उपविशन्ति? बानरेरा कोथाय बसे आछे? वानराः गवाक्षे उपविशन्ति। बानरेरा जानालाय बसे आछे। वानरस्य कतिपय पर्यायवाचकः शब्दः वद। बानरेर कयेकटी प्रतिशब्द बोलो। वानरस्य पर्यायवाचकः शब्दाः कपिः, मर्कटः, शाखामृगः च सन्ति। बानरेर प्रतिशब्द हलो कपिः, मर्कटः, शाखामृगः इत्यादि। अच्छा बंधुरा, तोमरा कमेंटे लिखे जानाओ बानरेर ল্যাজকে সংস্কৃতে কি বলে।